हरि ओम तदेव लगनं सुदिनं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं दैवबलं तदेव लक्ष्मीपते ते गृगमस्मरामि दीर्घानि विद्रन्ते सगाहस्तानि गङ्गणाते भागं सहस्रयोजनेव धनवानि तनमसिः हरिः ओम् सहस्रसेनघावरुघा सहस्राक्षा सहस्रपात सभूमिकं सर्वतः साङ्गुलम्ब पुरुष एवेदकं सर्वं भूतं यच्च भाव्यम् उतामितशेषानो यदन्नेनातिरोहति एतावानस्य महिमातो ध्याया सत्वा एतावानस्य महिमातो ध्यायास्य पूरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतं दिविः त्रिपादो धुदैतपुरुषः पादोऽसेहात् पुनः ततो विखण्डकात्मशासनान् शनेऽभिः ततो विराजजायत विराजो अधिपूरुषः स जातो अतिरिक्त तपस्यात भूमिमधो पुरः।